पंचमम संभाषणम माता पुत्रयोः संभाषणम गोविन्द किम् करोषित्वम पाठं पठामि अंब वत्स आपडं गत्वा आगच्छसि किम् अंब शीघ्रं लेखेत्वा गच्छामि केम आनयामि ततः वत्स आपणं गत्वा लवणम् शर्कराम् तण्डुलम् गुडम् द्विदलं च आनय भगिनीं वदतु अम्ब सा किं करोति सा अवकारम् क्षिप्त्वा पात्रं प्रक्षालयति दोण्यां जलम् पूरयति भूमिं वस्त्रेण मार्जयति पुष्पाणि आनीय मालां करोति एवं तस्याः बहूनि कार्याणि सन्ति भोः ममापि <coughs> पठनम् बहु अस्ति दश निमेषाभ्यन्तरे आपणं गत्वा आगच्छ अनन्तरं पाठान पठ तर्हि शीघ्रं धनं स्यूतं च ददातु अम्ब आगमनसमये द्वौ कूर्चौ